दुह्या च पचदण्ड इति अकथितं यदि सूत्रे यत् पठितम् अस्ति नाम कारिकायाम् अस्ति तदेव। यस्तन् पाठः अवगतः। कथं सन्ति भवन्तः सर्वे? सम्यक् सन्ति। अस्तु, पाठः अवगम्यते? पाठः अवगम्यते? कर्म विषयः कश्चन महान् भवति, अतः तत्र विशेषतया अवधानं सर्वैः देयम्। सः विषयः अवगम्यते चेत् प्रायः अग्रे विषयाः तथा न सन्ति। नाम क्वचित् क्वचित् आयान्ति, परम् एकत्र एव अहमिकया एवम् एकस्यामेव विभक्तौ एवं विषयाः न आगच्छन्ति प्रायः। यथा द्वितीया विभक्तौ इमे विषयाः सन्ति, तत्रापि कर्मसंज्ञायाम्। अत्रापि यदा अस्य कर्मवाच्यं वयं पश्यामः, तत्रापि कश्चन विचारः आयाति। तर्हि एतेषां विषयाणां पुनः स्मरणम्, अग्रिमसूत्रस्य विचारः, तदनन्तरम् एतेषां कर्मवाच्यं कथं भवति तस्मिन्नपि किञ्चित् विचाराः सन्ति, तदपि विचारयामः। किमस्ति अस्माकं प्रयोजनं, किमस्ति वाक्ये अस्माकं गतिर्भवेत्। अस्माकं गतिर्कुत्र भवेत्? वाक्येषु, भाषायाम् अस्माकं गतिर्भवेत्, वाक्यस्वरूपस्य ज्ञानम् अस्मासु भवेत्। तदर्थं ये ये विषयाः आयान्ति तान् विषयान् वयं ज्ञास्यामः। ये कर रहे हैं क्या? अस्तु, तर्हि यस्तन् पाठः किमासीत् स्मरन्ति किं? वदन्तु कश्चन केचन। अरे श्लोकं त्यजतु, विषयः कः आसीत् तं विषयम् आदौ वदतु। अरे बोलो जी। कर्म द्विविधम्, ईप्सित कर्म, ईप्सितं कर्म, अनीप्सित कर्म। अनीप्सितं कर्म। अनीप्सितं कर्म। तर्हि यत्र तु यः ईप्सित कर्म, यत् ईप्सित कर्म अस्ति, ईप्सितं कर्म अस्ति, ईप्सितं कर्म अस्ति, तत्तु मुख्य कर्म वाक्ये, तत्तु मुख्य कर्म अस्ति। यत् अनीप्सित कर्म अस्ति तत् गौण वा द्वितीय कर्म वर्तते वाक्ये। अनीप्सितं कर्म इत्येव वदतु इदानीम्। अन्यदपि किमपि आसीत्? अरे भवान् वदतु धीरे। अकथितं च इति सूत्रं वयं पठामः। तस्मिन् अविवक्षा, तस्मिन् वयं पठामः केचन धातवः सन्ति, तेषां धातवः ते धातवः द्विकर्मकाः सन्ति। अतः तस्मिन् वाक्ये यदि सा धातुः अस्ति, तस्मिन् वाक्ये अपादान अस्ति, यथा दोग्धि, दुहे धातु दोग्धि, गां दोग्धि दुग्धमिति वयं दृश्यामः, पश्यामः। यस्मिन् गौ इति अपादान अस्ति, परन्तु तथापि वयं द्वितीयायाः प्रयोगं कृतवान्, यतोहि वयं तत्र विवक्षा नास्ति, पादान अस्ति, तथापि वयं द्वितीया तत्र तत्र अपादानत्वेन विवक्षा नास्ति। कथं विवक्षा नास्ति? अपादानत्वेन विवक्षा नास्ति, अतः वयं तर्हि विवक्षा न भवति चेत् किं भवति? कर्मसंज्ञा भवति। कर्मसंज्ञा भवति। दुहादीनां धातूनां प्रयोगे यत् अपादानं, संप्रदानम्, अधिकरणं, तस्य तद्रूपेण नाम अपादानत्वेन, संप्रदानत्वेन, अधिकरणत्वेन यदि विवक्षा न भवति, तद्रूपेण वक्तुम इच्छा न भवति, उस रूप में यदि हम नहीं कहना चाहते हैं, भिन्नतया यदि वक्तुम इच्छामश्चेत् किं भवति? तत्र तस्य कर्मसंज्ञा भवति। तस्य किं भवति? इदानीं पश्यतु,
अत्र द्विधा स्थितिरस्ति। कतिधा स्थितिरस्ति? द्विधा स्थितिरस्ति। पश्यतु, दुः धातुरस्ति, दोग्धि इत्युच्यते। दोग्धि, किं दोग्धि? पयः दोग्धि। कस्मात् इति चेत् अपादानत्वेन विवक्षा अस्ति चेत् गोः किमुच्यते? गोः। साक्षात् दोहनक्रियायाम् एव गोः अन्वयस्य इच्छा अस्ति। गोः अन्वयः कर्तव्यः, परम् अपादानत्वेन इच्छा नास्ति चेत्, परं क्रियायाम् अन्वयः अस्ति, अपादानत्वेन वक्तुम् इच्छा नास्ति चेत् तत् किं भवति? कारकं भवति। तत्कारकं कर्म भवति। तत्कारकं किं भवति? कर्म भवति। पयः अस्ति, कस्य पयः? एवं यदा जिज्ञासा भवति तदानीं गो इत्यत्र क्या विभक्तिर्भवति? षष्ठी विभक्तिर्भवति। का विभक्तिर्भवति? षष्ठी। पयः दोग्धि, कस्य पयः? एवं जिज्ञासायां यदा गो इत्यस्य पयः इत्यनेन सह सम्बन्धः उच्यते तदानीं गो इति शब्दात् का विभक्तिर्भवति? षष्ठी। का विभक्तिर्भवति? गो इत्यस्य दोग्धि इत्यत्र साक्षात् अन्वयविवक्षायां किमुच्यते? गाम्। अत्र कर्मसंज्ञा क्रियते। यदि तत्र अवधित्वेन विवक्षा भवति चेत् किं भवति? अपादानसंज्ञा भवति। का संज्ञा भवति? अपादानसंज्ञा भवति। एवं हि सर्वत्रापि द्रष्टव्यम्। एवमेव सर्वत्र द्रष्टव्यम्। कारकम् अस्ति, अवधित्वेन विवक्षितं नास्ति चेत् तत् किं भवति? कर्म। किं भवति? कर्म। नाम क्रियया सह सम्बन्धः क्रियते चेत् तत्र अपादानत्वं भवति, कर्मत्वं वा भवति। यदि पयसा सह सम्बन्धः इष्यते चेत् तत्र किं भवति? सम्बन्धसामान्ये षष्ठी। तत्र का विभक्तिर्भवति? इदानीं भवद्भिः द्रष्टव्यम् अस्माकं विवक्षा किमस्ति। अहं किं वक्तुम् इच्छामि? कः प्रश्नः सम्मुखे अस्ति? सर्वस्यापि प्रश्नस्य उत्तरम् एकरूपेण दातुं न शक्यते। सर्वदा किमपि वस्तु एकरूपेण वर्णयितुं न शक्यते। अतः यथा वयं वक्तुम् इच्छामः तथा वयं कारकस्य प्रयोगं कुर्मः। एका एव लेखनी क्वचित् साधनत्वेन युज्यते, क्वचित् कर्तृत्वेन युज्यते। अस्ति न वा? तर्हि एक एव पदार्थः तद् बहुधा रूपेण किं भवति? अस्माभिः विवक्षितो भवति। येन रूपेण विवक्षितः तत्तत् रूपताम् आपनोति। स्पष्टं? कोई दिक्कत? ये तो हम ही बोल रहे हैं, तुम लोग भी कुछ बोलो। हम बोल रहे हैं तब तो कोई दिक्कत नहीं ही है, तब क्यों दिक्कत होनी है तुम लोग को? तो बताओ, सामने से समझ क्या रहे हो? कल भी हम ही बोल रहे थे, आज भी हम ही बोले जा रहे हैं। बोलो कुछ, क्या समझे? हाँ बोलो। यस्तन देव से भवन्ता गतवन्तः इतः किं पुस्तकं भवन्तः दृष्टवन्तः से तत्र अधसूत्रं भवन्तः दृष्टवन्तः किं? पुस्तकेषु अकथितञ्च इति सूत्रमस्ति, तत्र बहूनि उदाहरणानि सन्ति। किं भवद्भिः दृष्टानि तानि? तर्हि कथं भवन्तः अवगमिष्यन्ति? भंडारा है यहाँ पर, बाबा जी का भंडारा चल रहा है, चलो लूट के आते हैं। यदि हम पाठयामि भवन्तः न पश्यन्ते तो घोटी थोड़ी पिला रहे हैं हम। ब्रह्मापि यागत्य यदि पाठयति चेत् भवन्तं नैव वा पाठयितुं शक्नोति यदि भवन्तः नैव स्वयमेव भवन्तः अध्ययनं कुर्वन्ति। यदि स्वयमेव भवन्तः अभ्यासं नैव करिष्यन्ति, कोऽपि आगत्य पाठयेत् कदापि सा विद्या नैव उपयुक्ता भवति। भवन्तः जानन्तु। हाँ, ऐसे तो कुछ नहीं हो पाएगा। एक तरफ से टीचर बोले जा रहे हैं, यहाँ सुन लिए, प्रवचन चल रहा था, कुछ देर पहले वहाँ से प्रवचन चला, हम लोग का प्रसंग है, राम राम जी करके उठ के चल रही है। इससे क्या होने वाला है? कुछ नहीं होता है इससे। पाठयामि चेत् तस्य अभ्यासः कर्तव्यः। भवन्तः ग्रन्थान् पठन्ति किल, तत्र एतादृशः प्रयोगः कुत्र अस्ति तद् द्रष्टव्यं भवति। कर्मसंज्ञा उक्ता चेत् कुत्र कुत्र कर्मसंज्ञा अस्ति, तस्य कथं कर्मसंज्ञा अस्ति, तत्र कः व्यापारः अस्ति, तत्र किं फलमस्ति। यदि बुद्धौ नायाति चेत् पाठनं व्यर्थम्।
आचार्यात् पादमाधत्ते पादं शिष्य स्वमेधया पादं स ब्रह्मचारिभ्य पादं कालक्रमेण च। तो हमसे कितना पढ़ लेंगे आप, यदि आप लोग आपस में चर्चा नहीं करेंगे, यदि आप लोग खुद विचार नहीं करेंगे तो हमारा व्यर्थ है बोलना। इतना श्रम पूर्वक तो इन्होंने भी इतना मेहनत कर लिया है, इतना कुछ लगा दिया, हमको बुला रहे हैं, क्या मतलब है? किसी को बुला रहे हैं, कोई फर्क नहीं पड़ना है। पढ़ना है क्या कोई फर्क? हाँ, के धातवः सन्ति उच्चार्यन्ते एक बार। अरे अद्य भविष्यति किम् अद्य एतत् अग्रे पाठयामि किम्? भवन्तः धातून् स्मरन्ति? तर्हि पाठयामि अग्रे। यदा भवति चेत् पश्यामः। पश्यतु, दुः याच् तो मुष् पर्यन्त सहैव द्वादश धातवः पठिताः सन्ति। अनन्तरं नी ह्री कृष् वः इमे चत्वारः धातवः पठिताः सन्ति। इयं कारिका भाष्ये उक्ता अस्ति। परं भाष्यस्थम् आशयं मनसि कृत्वा दीक्षितेन किं कृतम्? एका अन्यैव कारिका रचिता। भाष्ये एवं इतोपि कारिकाः सन्ति। तं सर्वं विषयं संहृत्य दीक्षितेन किं कृतम्? एका अन्या कारिका स्वकीया रचिता। तत्र भाष्यस्थान् विषयान् ते एकस्यामेव कारिकायां ते ब्रुवन्ति, बोधयन्ति। तत्र 16 धातवः सन्ति। तत्र कति धातवः सन्ति? एकशः सन्ति। 4 धातवः अनन्तरं सन्ति। आहत्य 16 धातवः सन्ति। कति धातवः सन्ति? 16 धातवः सन्ति। तर्हि किमर्थम् एकत्र 12 धातून् पठति, अन्यत्र 4 धातून् पठति? एवं सः किमर्थं करोति? अयं प्रश्नः भवेत्। किं तत्र केवलं छन्दयोजनाय तथा क्रियते, छन्दसा योजना तथा भवतु, अथवा तत्रापि किमपि अस्ति प्रयोजनं चेत् उच्यते तत्रापि प्रयोजनम् अस्ति कि 12 धातुओं को एक साथ पढ़ा और 4 को अलग पढ़ा, तथा किमर्थं कृतं? तत्रापि किमपि किञ्चित् किमस्ति? प्रयोजनम् अस्ति। तत्रापि किमस्ति? किञ्चित् प्रयोजनम् अस्ति। किमस्ति प्रयोजनं? कर्मवाच्य विशिष्टम् अस्ति। तत्र कुत्र विशिष्टमस्ति? कर्म। पश्यतु, आगतं। तत्र पश्यतु, दुः याच् पच दण्ड रुधि प्रच्छि ची ब्रू शास् जी मथ मुष इमे 12 धातवः सन्ति। इमे कति धातवः सन्ति? 12 धातवः सन्ति। इमे कति धातवः सन्ति? 12 धातवः सन्ति। नी ह्री कृष् वः, नी ह्री कृष् वः इमे 4 धातवः पृथक्तया पठिताः सन्ति। अत्र पठने किं प्रयोजनं? नाम कर्मवाच्ये अस्ति किञ्चित् विशिष्टम्। अधः पठितानां धातूनां किञ्चित् पृथक्तया तत्र किमपि विशिष्टम् अस्ति कर्मवाच्ये। उपरि पठिताः ये धातवः सन्ति तत्र किञ्चित् विशिष्टं भवति कर्मवाच्ये। तत् किं विशिष्टम् अस्ति तदग्रे कालान्तरे अहं किञ्चित् वक्ष्यामि। अग्रिमं सूत्रविषयं किञ्चित् उक्त्वा यदा कर्मप्रयोगान् तत्र वक्ष्यामि तत्र सहैव अस्यापि उत्तरसूत्रविषयस्यापि कर्मत्वं कथं भवति तत् अहम् अनन्तरं वक्ष्यामि। इदानीं किञ्चित् अग्रे बोधयामि। अच्छा, अस्तु। सूत्रमस्ति गति बुद्धि प्रत्ययवसानार्थ शब्दकर्मा कर्मकाणाम् अणि कर्ता सणौ एवम् अस्ति स्थितिः। साक्षात् सूत्रविषयं वदामि। इदानीं समासादिकम् अत्र वक्तुम् अवसरः नास्ति। गति नाम
एवं कर्तव्यम् अर्थशब्दस्य तत्र प्रत्येकं सह सम्बन्धं करोतु। गत्यर्थ, गति नाम गत्यर्थ, बुद्ध्यर्थ, प्रत्यवसानार्थ, शब्दकर्मक अकर्मक एवं भवति। गत्यर्थ, बुद्ध्यर्थ, प्रत्यवसानार्थ, अकर्म शब्दकर्मक अकर्मक एवं पंचविधा धातवः। नाम गति ही अर्थो येषाम, जिनका अर्थ गति है, गमन जिनका अर्थ है कि नहीं है? गति जिनका गमन है, एक स्थान से दूसरे स्थान के लिए जाना ही क्या है? गति है। तदर्थं किं भवति? गति। तर्हि गति यस्य धातोः अर्थः भवति सः धातुः गत्यर्थ धातुः भवति। सः धातुः किं भवति? गत्यर्थकः धातुः भवति। बुद्धि, बुद्धिः ज्ञानम्, बुद्धिः ज्ञानम्, बुद्धिः ज्ञानम्। न्यायशास्त्रे गुणेषु अन्यतमगुणः अस्ति बुद्धिः। स च बुद्धिः ज्ञानापरपर्यायो भवति। ज्ञानस्यैव पर्यायत्वेन बुद्धिशब्दः प्रयुज्यते। तर्हि बुद्धिर्नाम ज्ञानं, बुद्धिः नाम ज्ञानं। तो बुद्धि यस्य अर्थः नाम ज्ञानं यस्य अर्थः सः किं भवति? बुद्ध्यर्थकः धातुः। सः किं भवति? बुद्ध्यर्थकः धातुः। प्रत्यवसानं, प्रत्यवसानं नाम भक्षणं, प्रत्यवसानं नाम भक्षणं। तो भक्षणं प्रत्यवसानम् अर्थः येषां ते धातवः किमुच्यन्ते? प्रत्यवसानार्थाः धातवः उच्यन्ते। ते किमुच्यन्ते? प्रत्यवसानार्थाः धातवः उच्यन्ते। नाम भक्षण तो समझते ही हो। शब्दकर्म अथवा शब्दकर्मक समान है, शब्दकर्म है ना, ठीक है, दोनों का समान ही अर्थ होगा। तो शब्दकर्म, शब्दः कर्म यस्य, शब्दः कर्म यस्य। कर्म मतलब क्या? कर्म पश्यतु द्विविधं भवति। द्विविधः कर्म शब्दः अस्ति। एकस्य कर्म नाम क्रिया, कर्म नाम क्रिया। एकश्च कर्म शब्दः रूढी अस्ति, नाम अत्र शास्त्रे रूढः अस्ति कर्मसंज्ञायां, कर्मसंज्ञा भवति, अनेन सूत्रेण कर्मसंज्ञा भवति। तर्हि अत्र कर्मपदेन कर्मसंज्ञा ग्राह्या। अत्र कर्मपदेन किं ग्राह्या? कर्मसंज्ञा ग्राह्या। तर्हि शब्दः कर्म कर्मकारकं यस्य, नाम कस्यचित् धातोः प्रयोगः कृतः, तस्य कर्म किं भवति? तस्मिन् धातौ यत् कर्म अस्ति तत् किमस्ति? शब्दवाचकं, शब्दरूपः कश्चन शब्दः अस्ति। नाम शब्दात्मकः कश्चन अर्थः अस्ति, तद्बोधकः शब्दः भवति चेत् तत् किं भवति? तादृशधातोः विषयेपि अस्य सूत्रस्य प्रवृत्तिर्भवति। अकर्मक किमस्ति? अकर्मक अविद्यमानं कर्म नाम कर्मकारकम्, अविद्यमानं कर्म येषां ते अकर्मकाः। किं भवति? अविद्यमानं कर्म येषां ते अकर्मकाः। नाम यस्य धातोः कर्म न भवति, यस्य धातोः प्रयोगे कस्यचित् कर्मसंज्ञा न भवति, तादृशः धातुः किमुच्यते? अकर्मक धातुरुच्यते। तादृश धातुः किमुच्यते? अकर्मक धातुः उच्यते। सकर्मकः अकर्मकः एवं हि द्विविधः धातुः भवति। भवन्तः जानन्ति? सकर्मकः अकर्मकः द्विविधः धातुः भवति। फलव्यधिकरणव्यापारवाचकत्वं सकर्मकत्वं, फलसमानाधिकरणव्यापारवाचकत्वं अकर्मकत्वं। जानन्ति सर्वं? समझते हो नहीं समझते हो? अथवा सामान्यतः ये तो समझो कि जहाँ पर फल और व्यापार दोनों का अधिकरण एक ही होता हो, जिस धातु का, वो धातु अकर्मक है। जहाँ फल और व्यापार अलग अलग अधिकरण में रहते हैं, वो धातु क्या होती हैं? सकर्मक होती हैं। जैसे हमने कहा पच धातु, तो पच का अर्थ क्या है? पच धातु का फल क्या है? मृदुता उत्पन्न करना, और उसका कोई व्यापार भी है। तो व्यापार कौन करता है? जो पका रहा है, देवदत्त आदि जो भी व्यक्ति है,
और मृदुता किस में रहती है? तंडुलादि में रहती है, जिसको ही पका रहे हैं। हाँ, तो फल पृथक अधिकरण में है, व्यापार पृथक अधिकरण में है, तो दोनों का क्या हुआ? व्यधिकरण हो गए। दोनों क्या हो गए? व्यधिकरण। दोनों क्या हो गए? विरुद्ध अधिकरण हो गया दोनों का, एक अधिकरण नहीं हुआ। तो विरुद्ध अधिकरण होने के कारण ये क्या होते हैं? व्यधिकरण। इसको हम क्या कहते हैं? व्यधिकरण। तो ऐसे जो धातुएं हैं उनको हम क्या कहेंगे? सकर्मक। किं कथयामः तम? सकर्मक धातु एवं कथयामः। अकर्मकः नाम व्यापारः यत्र तिष्ठति तत्र फलमपि तिष्ठति। यथा कश्चन शेते शयनं करोति कश्चन। किमर्थं शयनं करोति? तस्य शरीरे या पीड़ा अस्ति सा गता भवेत्, तस्य शरीरे तस्य किं भवेत्? आत्मनि सुखं जायेत। तर्हि सुखं कुत्र जायते? यः शेते शयनक्रियां क करोति स एव करोति। तत् फलमपि तत्रैव अस्ति, व्यापारोऽपि तत्रैव अस्ति। तर्हि किं भवति? व्यापारस्य यत् अधिकरणम् अस्ति तदेव अधिकरणं फलस्यापि भवति इति व्यापारसमानाधिकरण फलं भवति। किं भवति? व्यापारसमानाधिकरणं फलं भवति। अतः एतादृशः धातु किं भवति? अकर्मकः। किं भवति? ये हमने आपको सामान्य बात कही, यही एक स्वरूप नहीं है, और भी कई प्रकार के स्वरूप होते हैं सकर्मक अकर्मक देखने के। अकर्मकों को भी सकर्मक बनाया जा सकता है, सकर्मक को भी अकर्मक बनाया जा सकता है। तो प्रपंच बहुत बड़ा है, फिर भी किंचित किंचित जानते चलिए, ठीक है ना? हाँ, आनंद करिए, थोड़ा बहुत समझते रहिए, ठीक है? एतावत् ज्ञातं भवद्भिः? स्पष्टमस्ति? चलो तो तर्हि अकर्मकः यः धातुः अस्ति तस्मिन् विषये इदं सूत्रं प्रवर्तते। गत्यर्थकः यः धातुरस्ति तत्रापि इदं सूत्रं प्रवर्तते। बुद्ध्यर्थकः यः धातुरस्ति तत्रापि इदं प्रवर्तते। प्रत्यवसानं नाम भक्षणं सः अर्थो यस्य धातोः तत्रापि इदं सूत्रं प्रवर्तते। शब्दः कर्मकारकं यत्र भवति तत्रापि इदं सूत्रं प्रवर्तते। तर्हि केषां धातूनां विषये इदं सूत्रं प्रवर्तते इति भवद्भिः ज्ञातं। स्पष्टम? आज संख्या थोड़ी कम लग रही है, कहाँ है जी सब? कम है क्या या पर्याप्त है? पर्याप्त है, चलो ठीक है। तर्हि केषां धातूनां विषये इदं सूत्रं प्रवर्तते इति भवन्तः ज्ञातवन्तः। इदानीम् अणिकर्ता सणौ इदं ज्ञेयं भवति। अणिकर्ता सणौ, अणि मतलब अन्यंतावस्था, अणि मतलब न्यंतावस्था। आप अभी इतना समझिए, अणि इत्यस्य कः अर्थः? अन्यंतावस्था। अणि इत्यनेन किं तात्पर्यमस्ति? न्यंतावस्था। भवन्तः न्यन्तं जानन्ति, अन्यन्तं जानन्ति किं? न जानन्ति। सम्यक् इदानीं ज्ञास्यन्ति, चिन्ता मास्तु। पश्यतु, णिच् प्रत्ययः अस्ति। कः प्रत्ययः? णिच् प्रत्ययः। तत्र किं शिष्यते? तत्र चकारं परित्यजतु, तत्र णि इति भवति। णि अन्ते यस्य सः न्यन्तः, सः न्यन्तः। यस्य अन्ते नास्ति सः अन्यन्तः, सः किं भवति? अन्यन्तः। सरि न्यन्त किं भवति? अन्यन्त किं भवति? इदं ज्ञातं। णिच् प्रत्यय जिसके अंत में है सः किम् उच्यते? न्यन्तः। सः किम् उच्यते? और णि जिसके अंत में नहीं है वह क्या कहलाता है? अन्यन्त। सः किम् उच्यते? अन्यन्त। इदानीम् उक्तं। तर्हि न्यन्त विशिष्टम् इति किमपि वाक्यमस्ति? पश्यतु, णि यस्य अन्ते अस्ति स किं भवति? न्यन्त। णि यस्य अन्ते नास्ति स किं भवति? अन्यन्त। ये हो गया न्यंत और ये हो गया अन्यंत। तो न्यंत जो है वह धातु की, जिसके अंत में णिच है वह धातु की न्यंतावस्था है। जहाँ पर णिच नहीं है वह धातु की अन्यंतावस्था है। तर्हि न्यंतावस्था अन्यंतावस्था इदं ज्ञातम। ये समझे कि नहीं समझे? न्यंतावस्था अन्यंतावस्था ज्ञातम। जब धातु से हम णिच करेंगे तर्हि
सा अवस्था धातोः का अवस्था होती? ण्यन्तावस्था। सा का अवस्था होती? यदि ऋच न भवति धातोः तर्हि धातोः सा का अवस्था होती? अण्यन्तावस्था। सा का अवस्था होती? अण्यन्तावस्था। तर्हि अन्यन्तानां तर्हि अण्यन्तावस्था इत्यमुच्यते। स्पष्टं? तर्हि अणि इत्यस्य किं किं तात्पर्यमस्ति? अणि इत्यस्य अणि इत्यनेन किं तात्पर्यमस्ति? अन्यन्तावस्था विवक्षिता अस्ति। णि इत्यनेन किं विवक्ष्यते? किं विवक्ष्यते? अणि इत्यस्य कः अर्थः? णि इत्यस्य कः अर्थः? ण्यन्तावस्था। स्पष्टं? अणि इत्यस्य अन्यन्तावस्था अर्थः अस्ति, णि इत्यस्य ण्यन्तावस्था अर्थः अस्ति। अवगतः? कर्ता इत्यस्य उभयत्रापि सम्बन्धः अस्ति। स इत्यनेन कर्ता इति उच्यते। तर्हि अणि यः कर्ता सः अणौ कर्म भवति। एवं किं किं अन्वयः अस्ति। अणि अथवा अणौ, अणि इत्यनेन अणौ, सप्तमी में समझना है। तो अणौ नाम अन्यन्तावस्थायां यः कर्ता सः कर्ता णौ नाम ण्यन्तावस्थायां किं भवति? कर्म भवति। किं भवति? कर्म भवति। तो अन्यन्तावस्था में जो कर्ता है वही कर्ता अन्यन्तावस्था में क्या हो जाएगा? कर्म। क्या हो जाएगा? कर्म। कदा? यदि धातुः गत्यर्थकः अस्ति, ज्ञानार्थकः अस्ति, भक्षणार्थकः अस्ति, शब्दकर्मकः अस्ति, अकर्मकः अस्ति चेत् तर्हि एवं वक्तव्यं नाम गत्यर्थकस्य धातोः अन्यन्तावस्थायां यः कर्ता अस्ति सः कर्ता ण्यन्तावस्थायां किं भवति? कर्म। किं भवति? कर्म। ज्ञानार्थकस्य धातोः अन्यन्तावस्थायां वदतु। एक सह वक्ता सही वदन्तु। एवं कथं वदन्ति भो? आप लोग इस साथ कुछ पाठ वाठ करते कि नहीं करते हैं? तर्हि तद्वदेव वक्तव्यं भवति। वदन्तु इदानीं बुद्ध्यर्थकस्य अर्थं वदन्तु। एकत्र मया उच्यते, अन्यत्र भवन्तः स्वयमेव वक्ष्यन्ते, अतः ध्यानेन शृण्वन्तु। अहं गत्यर्थकविषये वदामि। गत्यर्थकधातोः अन्यन्तावस्थायाः यः कर्ता सः ण्यन्तावस्थायां कर्मसंज्ञको भवति। पुनः शृण्वन्तु। गत्यर्थकधातोः अन्यन्तावस्थायाः यः कर्ता सः ण्यन्तावस्थायां कर्मसंज्ञको भवति। स्पष्टम्? इदानीं बुद्ध्यर्थकविषये वदतु। एवं प्रत्यवसानार्थक विषय वदतु। सही से बैठो। शब्द कर्मक विषय वदतु। अकर्मक विषय। कर्म संज्ञको भवति। इदानीं भवद्भिः अर्थः अवगतः। न वदन्ति चेत् ज्ञात्वा एव न भवति, भवन्तः जानन्ति न वा? इदानीं ज्ञातं। मया यदा उक्तं भवद्भिः वक्तव्यं, तर्हि पुनः वदन्तु भवन्तः आचार्य। वदति किमपि गच्छति
तर्हि यत् यद् वदामि तत् सावधानतया शृण्वन्तु। क्वापि कमपि किमपि प्रष्टुं शक्नोमि, अतः ध्यानेन शृण्वन्तु। स्पष्टं? तर्हि अस्य सूत्रस्य अर्थः अवगतः। ण्यन्तावस्थायाम् अन्यन्तावस्थायां केचन शब्दाः इतोपि भवद्भिः ज्ञेयाः, परं शनैः शनैः बोधयामि, चिन्ता मास्तु। इदानीं पश्यतु, किमपि सामान्येन वदामि। णिच् प्रत्ययः द्विविधः अस्ति। णिच् प्रत्ययः कतिविधः अस्ति? द्विविधः अस्ति। एकः स्वार्थिकः णिच् अस्ति, एकः प्रेरणार्थकः णिच् अस्ति। एकः स्वार्थिकः णिच् अस्ति, अपरः प्रेरणार्थकः णिच् अस्ति। णिच् प्रत्ययः कतिविधः अस्ति? द्विविधः। स्वार्थिकः प्रेरणार्थकः कतिविधः अस्ति? द्विविधः। द्विविधः अस्ति। कतिविधः अस्ति? कः कः अस्ति सः भेदः? स्वार्थिकः प्रेरणार्थकः। पश्यतु, एकं सूत्रमस्ति, सुदीर्घं भवति। सत्यावपासरोपवीणात् एवं कृत्वा अस्ति, अन्ते अस्ति च्वरादिभ्यो णिच्। किमस्ति? च्वरादिभ्यो णिच्। तर्हि च्वरादिगणपठितेभ्यः धातुभ्यः यः णिच् प्रत्ययः विधीयते, सः णिच् प्रत्ययः स्वार्थिकः अस्ति। सः किमस्ति? स्वार्थिकः अस्ति। तत्र किमपि उक्तं किम्? च्वरादिगणपठितेभ्यः धातुभ्यः यः णिच् प्रत्ययः विधीयते, सः स्वार्थिकः णिच् अस्ति। सः णिच् कीदृशः अस्ति? स्वार्थिकः णिच् अस्ति। नाम पश्यतु, तत्र तस्य णिच् प्रत्ययस्य कश्चनपि अर्थः स्वतन्त्रतया नास्ति। स्वकीयः कश्चनपि अर्थः नास्ति। कमपि अर्थविशेषं सः प्रत्ययः नैव प्रतिपादयति। परम् एकं सूत्रमस्ति हेतुमति च। किमस्ति सूत्रं? हेतुमति च। तेन यत्र णिच् प्रत्ययः विधीयते तत्र कश्चन अर्थविशेषः गम्यते। स च अर्थविशेषः प्रेरणा। तत्र कः अर्थः अस्ति? प्रेरणा। पश्यतु, यथा देवदत्तः गृहं गच्छति। किमस्ति? देवदत्तः गृहं गच्छति। देवदत्त घर जा रहा है, सम्यक् अस्ति। परम एवं नास्ति यत् तस्य स्वकीय स्वयमेव इच्छा जाता अहं गृहं गच्छामि। केनचित् सः प्रेरितः अस्ति। केनचित् सः प्रेरितः, अयि भोः भवान् गृहं गच्छतु, भवतां पितुः स्वास्थ्यं सम्यक् नास्ति, भवन्तं माता बहुकालात् प्रतीक्षते, आनयतु किमपि विशिष्टं मत्कृतेपि, अतः शीघ्रं गच्छ, गृहे बहु किमपि निर्मीयमानमस्ति। एवं केनचित् उच्यते, अस्तु एवमस्ति, गच्छामि। पिता अपि सम्यक् नास्ति, इदानीं गृहे अन्येपि आगताः सन्ति, माता अपि बहुकालात् प्रतीक्षते, बहु किमपि निर्मीयमानं, झटिति गच्छामि। केनचित् सः प्रेरितः। इदानीं सः किं भवति? प्रेरितः सन् सः रामः गच्छति, देवदत्तः गच्छति। तर्हि अत्र प्रेरणारूपः अर्थः प्रतीयते। एतादृशम् अर्थं वक्तुं यदा णिच् प्रत्ययः आगच्छति, सः णिच् प्रत्ययः हेतुमति च इति सूत्रेण विधीयते। सः णिच् केन विधीयते? हेतुमति च अनेन सूत्रेण विधीयते। तर्हि अत्र ण्यन्तावस्था यदुच्यते, सा अवस्था णि इत्यनेन प्रेरणार्थकः णिच् ग्राह्यः। तत्र णिच् कीदृशः ग्राह्यः? प्रेरणार्थकः णिच् ग्राह्यः। स्वार्थिको णिच् तत्र नोच्यते। अवगतः? तर्हि कः अर्थः पर्यवसितः? नाम यदा प्रेरणार्थकः णिच् कस्माच्चित् धातोः न विहितः,
सा अवस्था तस्य धातोः अन्यन्था अवस्था भवति। तस्याम् अवस्थायां तस्य यः कर्ता अस्ति सः कर्ता कर्म संज्ञां प्राप्नोति यदा तस्मात् धातोः प्रेरणार्थकः णिच् आयाति। तस्मात् धातोः प्रेरणार्थकः णिच् आयाति। इतनी बात समझनी है कि प्रेरणार्थक णिच् जिस जब तक नहीं हुआ है उस समय का जो कर्ता है वह कर्ता कर्म हो जाएगा जब प्रेरणार्थक णिच् बाद में आएगा तो। णिच् मतलब प्रेरणार्थक णिच्। णिच् मतलब कैसा णिच् है? प्रेरणार्थक णिच् अस्ति। अवगतः? तो कश्चन पचति एवं ब्रूमः। कश्चन पचति तो रामः ओदनं पचति। रामः ओदनं पचति। श्यामः रामं प्रेरयति इति श्यामः रामं ओदनं पाचयति। किं भवति? श्यामः मेण रामेण ओदनं पाचयति। अच्छा हम रामम बोल दिए थे ना, रामेण कर लो। श्यामः रामेण ओदनं पाचयति। अवगतः? तो कथम प्रेरणार्थक णिच् प्रयुज्यते अयम विषयः अवगतः? णिच् प्रत्यय का प्रयोग किस अवस्था में होता है, कैसे रूप में होता है, ये बात पकड़ में आई कि नहीं आई? रूप कैसे बनेंगे वो एक अलग विषय है। अयि तदिदानीं पाठयामि चेत् बहुकाल तस्मिन्नेव गच्छति, अतः तन्न पाठयामि। केवलं प्रयोग विषयम् इदानीं वदामि। भवन्तः कालान्तरे णिच् प्रत्ययेन कथं शब्दाः निष्पद्यन्ते तत्सर्वं भवन्तः ज्ञास्यन्ति। पचति इति अन्यन्तावस्था अस्ति। इदानीं पश्यतु, तो पचति किमस्ति? अन्यन्तावस्था। तस्य ण्यन्तावस्था किं भवति? पाचयति। तस्य ण्यन्तावस्था किं भवति? पाचयति। पचति का अवस्था अस्ति? अन्यन्तावस्था। कीदृशी अवस्था अस्ति? तस्य ण्यन्तावस्था किमस्ति? पाचयति। स्पष्टं? कोई दिक्कत? इदानीम् अस्य सूत्रस्य उदाहरणं पश्यामः। दीक्षितः बहुश्रमी अस्ति। तादृशं श्लोकं सः पश्यति यत्र एकत्रैव सर्वे प्रयोगाः स्युः। तर्हि एकस्मिन्नेव श्लोके अस्य सूत्रस्य सर्वाणि उदाहरणानि प्राप्यन्ते। भट्टेः इदं अयं श्लोकः स्यात् उत देवी भागवतस्य अस्ति। क्वचित् अयं श्लोकः अस्ति। पश्यतु, मे श्रीहरिः मे गतिः। श्रीहरिः मे गतिः अस्य अन्वयं पश्यतु। श्रीहरिः मे गतिः भवतु एवं वाक्ययोजना अस्ति। कीदृशः हरिः मे गतिः भवतु इदानीम् आकांक्षा होती, कैसे हरि जो है हमारी गति बने, हमारे जो है वो बने। इदानीं स इत्यस्य आकांक्षा पूर्णाय पूर्वाणि वाक्यानि सन्ति, पूर्वपात्तानि वाक्यानि सन्ति। कीदृशः हरिः? शत्रून् अगमयत् स्वर्गम्। यः यः हरिः शत्रून् स्वर्गम् अगमयत् सः हरिः मे गतिः भवतु। एवं एवमेव यः हरिः स्वान् वेदार्थम् अवेदयत् सः श्रीहरिः मे गतिर्भवतु। एवमेव यः देवान् अमृतम् आशयत् सः श्रीहरिः मे गतिः भवतु। एवमेव यः विधिं वेदम् अध्यापयत्, यः विधिं वेदम् अध्यापयत् सः हरिः सः श्रीहरिः मे गतिः भवतु। अन्तिममस्ति यः पृथ्वीं सलिले आसयत् सः श्रीहरिः मे गतिः भवतु। एवं वाक्यस्य योजना अस्ति। एकम् एकं वाक्यं द्रष्टव्यम्।
यथाक्रमम् उदाहरणमस्ति वयं पश्यामः। अत्र ण्यन्तं रूपम् अत्र प्रतिपादितमस्ति, तस्य अन्यन्तावस्थायां कीदृशं वाक्यस्वरूपं भवति, तस्य कथम् अन्यन्तावस्थायाः कर्तुः ण्यन्तावस्थायां कर्मसंज्ञा भवति, एतत् सर्वम् इदानीं वयं पश्यामः। पश्यतु, शत्रवः स्वर्गम् अगच्छन्, किं भवति वाक्यं? शत्रवः स्वर्गम् अगच्छन्, किं भवति वाक्यं? शत्रवः स्वर्गम् अगच्छन्, एवं वाक्यमस्ति। ये शत्रवः सन्ति ते कुत्र गच्छन्? स्वर्गं। कुत्र गच्छन्? स्वर्गम्, एवमस्ति वाक्यं। शत्रवः इति अत्र किं भवति? अस्मिन् वाक्ये क्रियापदं किमस्ति? अगच्छन्। किमस्ति? तत्र कः धातुः भवति? गम् धातुः। अगच्छन् इति ण्यन्तावस्था अस्ति उत अन्यन्तावस्था अस्ति? अन्यन्तावस्था अस्ति। गम् धातोः अन्यन्तावस्था अस्ति अत्र वाक्ये अगच्छन्। किमस्ति? अगच्छन्। अगच्छन् क्रियायाः कर्ता कः अस्ति? शत्रवः। कः अस्ति? तर्हि अन्यन्तावस्था अस्ति, गत्यर्थक धातुः भवति गम् धातुः, तस्य अन्यन्तावस्था भवति अगच्छन् इति। एतादृश्याः अवस्थायाः कर्ता कः अस्ति? शत्रवः। अयं शत्रवः इति यदस्ति स ण्यन्तावस्थायां किं भवति? कर्मसंज्ञको भवति। कथं? पश्यतु, शत्रवः स्वर्गम् अगच्छन्, तेषां तथा दृष्टं नास्ति, तथापि भगवान् हरिः किं करोति? तथा कृपां करोति यत्तेपि कुत्र गच्छन्ति? स्वर्गं गच्छन्ति। अतः हरिः तत्र प्रेरणाभूतः भवति, प्रेरको भवति। अतः हरिः तान् प्रेरयति, हरिः तान् प्रेरयति। शत्रवः स्वर्गम् अगच्छन्, हरिः तान् प्रैरयत्, हरिः तान् प्रैरयत् इति। अब इदानीं पश्यतु, शत्रवः स्वर्गम् अगच्छन्, अत्र अन्यन्तावस्थायाः यः कर्ता अस्ति शत्रवः। इदानीं हरिः प्रेरयति इति विवक्षायां यदा णिच् प्रत्ययः क्रियते गम् धातोः, तर्हि किं भविष्यति रूपं? गम् धातोः अगमयत्। किं भवति? अगमि इति धातुः भवति, तस्य अगमयत्, अगमयताम्, अगमयन् एवं रूपं भविष्यति। तर्हि हरिः अगमयत्, स्वर्गं पूर्वता एव कर्म आसीत्। शत्रवः यत् पूर्वं किमासीत्? कर्तृसंज्ञकम् आसीत्, इदानीं किं भवति? कर्मसंज्ञको भवति। इदानीं किं भवति? कर्मसंज्ञको भवति। तर्हि रूपं भवति हरिः शत्रून् स्वर्गम् अगमयत्। किं भवति वाक्यं? हरिः शत्रून् स्वर्गम् अगमयत्। स्पष्टमस्ति? स्पष्टम्? अस्तु, एकं मां बोधयतु, अहं न जानामि। शत्रवः अगच्छन् इत्युक्तम्, अगच्छन् बहुवचनरूपं भवति, भवति। तर्हि अत्रापि अगमयन् इति भवेत्, अत्र अगमयत् इति कथं भवति? तर्हि हरिः कर्ता तत्र एक एव अस्ति। कति अस्ति? एक एव अस्ति। अतः कर्तृवाचकस्य इदं रूपं भवति। अतः किं भवति? अत्र एकवचनं। किमस्ति? एकवचनं। कर्ता एक एव अस्ति। तत्र शत्रवः इति बहवः कर्तारः सन्ति इति कृत्वा तत्र क्रियापदमपि अगच्छन् इति बहुवचने आगच्छति। शोभनम्। अरे आप लोग समझ रहे हो नहीं? पीछे में सम्यक आयाति? शोभनम्। पीछे समझ रहे हो? आप लोग समझ रहे हैं? चलिए, तो आप खड़े होइए। हाँ, स्वर्ग इत्यस्य कर्मसंज्ञा केन भवति? स्वर्गम् इत्यस्ति कर्मस्ति न वा? अरे तत्र किमपि नास्ति, अत्रैव स्वर्गम् इति कर्मसंज्ञकमस्ति, तस्य कर्मसंज्ञा केन भवति?
कश्चन वक्ष्यति? अरे स्वर्गमित्यस्य हाँ केना सब जाओगे जो है जीरो में है? देखा स्वर्गम गति बुद्धि में आया, लगा दिए जो है गति बुद्धि सूत्र है? ऐसा नहीं करना है। गति बुद्धि सूत्र न कस्य कर्म संज्ञा विधीयते? हाँ शत्रून् इत्यत्र यत् कर्म अस्ति तदेव केन सूत्रेण विधीयते? गति बुद्धि सूत्रेण। हमेशा आँख खोल के देखना है और दिमाग की जो है ना बैठ गई हैं उनको भी तरफ खोलना है, ठीक है? पानी वानी पी के नहीं आते हो? चलो इदानीं पश्यामः। वेदार्थं स्वान् अवेदयत्। वेदार्थं स्वान् वदतु किं भविष्यति अन्यन्तावस्था। अस्तु अत्र कर्तृपदं किमस्ति? कः वक्ष्यते? अत्र कर्तृपदं किमस्ति? अरे अन्यन्तावस्थायां पृच्छामि। हाँ स्व तस्य वस्तुतः रूपं किं किं भविष्यति? इदानीं तथा वक्तव्यम्। स्वः इति भवति चेत् स्वान् इति रूपं भवति किम्? स्वाहा एवं भवति किम्? तस्य सर्वनाम संज्ञा भवति किम्? तस्वे स्वे सुमज्ञाति धनाख्यायाम् एवमस्ति न? स्वे स्वाहा यथा भवति चिन्ता नास्ति, स्वाहा अपि वक्तुं शक्यते। तस्वे वेदार्थम् अविदुः। स्वे वेदार्थम् अविदुः किं भवति? स्वे वेदार्थम् अविदुः हरिः तान् प्रैरयत्। हरिः तान् प्रैरयत् इति हरिः स्वान् वेदार्थम् अवेदयत्। स्पष्टमस्ति? स्वे वेदार्थम् अविदुः हरिः तान् प्रैरयत् इति हरिः स्वान्, स्वे इति बहुवचनस्य अस्ति, तर्हि स्वान् आत्मीयान् वेदार्थम् अवेदयत्। स्वशब्दः अत्र आत्मीयपरः अस्ति। आत्मीय लोगों को, बंधुजनों को क्या किया? वेद को बताया। ऐसा वेदार्थम, वेदस्य अर्थम सह अबोधयत् एवमस्ति। अवगतः? देवान् अमृतम् आशयत् किं भवति? अरे अन्यन्तावस्था। आश्नन् किं भवति? आश्नन्। देवाः अमृतम् आश्नन् किं भवति? देवाः अमृतम् आश्नन्। स्वयमेव ते पीतवन्तः किम्? अरे असुराः बहु आसन् तत्र। तर्हि मोहिनीरूपेण ते किं भवति? इदानीं तत्र हरिः तत्र प्रेरको भवति। तर्हि हरिः देवान् अमृतम् आशयत्। हरिः देवान् आश्नन् इत्यस्ति, तस्यैव किं भवति? आशयत्। अवगतः? देवाः इत्यासन्, अतः देवान् इति रूपं भवति। विधिः, विधिर्नाम ब्रह्मा, विधिः ब्रह्मा। विधिः इदानीं वदतु, वाक्यं वदतु इदानीं। विधिः वेदम् अध्ययित। विधिः वेदम् अध्ययित किं भवति? विधिः वेदम् अध्ययित हरिः तं प्रैरयत् इति हरिः विधिं वेदम् अध्यापयत्। हरिः विधिं वेदम् अध्यापयत्। तद्वदेव इदानीं पश्यतु, शत्रून् स्वर्गम् अगमयत्। अस्तु, एवं सर्वस्यापि अन्यन्तावस्थां वदामि, तदनन्तरं वक्ष्यामि। सलिले पृथ्वीम् आसयत्
एवमस्ति। तर्हि अन्यन्तावस्था किं भविष्यति? आस्त, पृथ्वी सलिले आस्त, हरिः तां प्रैरयत् इति हरिः पृथ्वीं सलिले आसयत्। स्पष्टमस्ति उदाहरणम्? इदानीं पश्यतु, गत्यर्थकः धातुः भवति गम धातुः। गत्यर्थकः धातुः किमस्ति? गम धातुः। तर्हि तद्योगे अन्यन्तावस्थाकर्ता अस्ति शत्रवः, स किं भवति? कर्मसंज्ञको भवति। स्पष्टं? गत् बुद्ध्यर्थक ज्ञानार्थक विदज्ञाने, विज्ञाने इति धातुरस्ति। अविदुः तस्य लङ्लकारस्य रूपं, तस्य किं भवति रूपम्? अवेदयत्। किं भवति? अवेदयत्। अत्र विज्ञाने किमस्ति धातुः? विज्ञाने। ज्ञानार्थकः धातुरस्ति। कीदृशः अस्ति? ज्ञानार्थकः धातुरस्ति। एवमपि अत्र ध्येयं भवति, ज्ञानार्थकः धातुः द्विविधः, एकः ज्ञानविशेषवाचकः, एकः ज्ञानसामान्यवाचकः। ज्ञानविशेष ज्ञानसामान्य भवन्तः जानन्ति? पश्यतु, मैं जानता हूँ, एवं एकम् इदं वाक्यमस्ति। द्वितीयं किमस्ति? मैं देखता हूँ, मैं सुनता हूँ, मैं चखता हूँ, एवम् उच्यते। तर्हि रसनेन्द्रियेण यद् ज्ञानं जन्यते तदेव खलु ज्ञानमेव अस्ति। श्रूयते यत् तदपि किमस्ति? ज्ञानविशेषमस्ति। अवगतः? तर्हि अत्र तादृशज्ञानविशेषवाचकधातूनामत्र ग्रहणं नास्ति। अत्र बुद्धि इत्यनेन ज्ञानसामान्यवाचकाः एव धातवः गृह्यन्ते। स्पष्टं? तर्हि विज्ञाने किमस्ति धातुः? विज्ञाने, तस्यैव अत्र किं भविष्यति? ग्रहणं भविष्यति। अब क्यों होता है, कैसे होता है? यदा ग्रन्थपङ्क्तिं भवन्तः पठन्ति तदा ज्ञास्यन्ति। इदानीं केवलं बोधयामि। स्पष्टं? तर्हि ज्ञानार्थकः धातुः भवति विद् धातुः, तस्य अन्यन्तावस्थाया कर्ता कः अस्ति? स्वे। कः अस्ति? स्वे। तस्य किं भवति? कर्मसंज्ञा। तस्य किं भवति? प्रत्यवसानं भक्षणं। तादृशः धातुः किमस्ति? आशयत्। किमस्ति? अशभोजन इति धातुः अस्ति। तर्हि भक्षणार्थकः धातुरस्ति अश धातुः, अशनाति इति रूपं भवति। तर्हि भक्षणार्थकः धातुरस्ति अश धातुः, तस्य अन्यन्तावस्थायां कर्ता कः अस्ति? देवाः। कः अस्ति? तस्य किं भवति? कर्मसंज्ञा। किं भवति? तो गति बुद्धि प्रत्यवसान शब्दकर्म। किमस्ति? शब्दकर्म। पश्यतु, अत्र अधिपूर्वक इङ् धातुरस्ति, तस्य प्रयोगः कृतः। तत् इदानीम् अन्यन्तावस्थायाम् अस्य वाक्यस्य स्वरूपं किं भवति? विधिः वेदम् अध्ययत। किमस्ति? विधिः वेदम् अध्ययत। एवमस्ति। तर्हि इङ् धातोः विधिः वेदम् अध्ययत। अत्र अध्ययनक्रियायाः कर्म किमस्ति? वेदं। किमस्ति? वेदो नाम किं? शब्दराशिः। वेदो नाम शब्दराशिः। अतः शब्दस्वरूपः यः वेदः अस्ति तदेव अत्र किमस्ति? कर्म अस्ति, कर्मसंज्ञकः अस्ति। अतः अत्र इङ् धातुः किं भवति? शब्दकर्मकः भवति। किं भवति? शब्दकर्मकः भवति। अत्र कर्ता अस्ति विधिः, तस्य किं भवति? नन्तावस्थायां कर्मसंज्ञा। नन्तावस्थायां किं भवति? कर्मसंज्ञा। अवगतः? अरे अधिपूर्वक इङ् धातुरस्ति, तस्य कर्म किमस्ति? वेदं। वेदं किमस्ति? शब्दातिरिक्तः कश्चन अन्यः अस्ति किं? नास्ति। शब्दराशि, शब्दस्यैव खलु समूहः अस्ति वेदः। अतः शब्दात्मकः भवति वेदः, तदेव तस्यैव किमस्ति? कर्मसंज्ञा अस्ति। तस्यैव किमस्ति? कर्मसंज्ञा अस्ति। अतः शब्दः कर्मकारकं यस्य अधिपूर्वक इङ् धातोः, तस्य अन्यन्तावस्थायाः यः कर्ता अस्ति विधिः, तस्य अन्यन्तावस्थायां किं भवति? कर्मसंज्ञा। किं भवति? एवं नास्ति यत् अधिपूर्वक इङ् धातुः यत्रापि लभ्यते, यत्र कुत्रापि सर्वत्र ततः भवति, एवं नास्ति। यदा शब्दः किं भवति? कर्म भवति, कर्मसंज्ञको भवति, तदानीमेव अस्य सूत्रस्य प्रवृत्तिः वक्तव्या। एवमेव पश्यतु, अकर्मक
आश आस उपवेशने इति धातुरस्ति। आस उपवेशने अयं धातुः अकर्मकः अस्ति। अयं धातुः कीदृशः अस्ति? अकर्मकः अस्ति। यः उपविशति उपवेशनस्य फलमपि तत्रैव तिष्ठति इति कृत्वा किं भवति? आस् धातुः अकर्मकः। आस् धातुः किमस्ति? अकर्मकः धातुः अस्ति। कीदृशः धातुः अस्ति? अकर्मकः। तस्य अन्यन्तावस्था भवति इदानीम् अस्य वाक्यस्य पृथ्वी सलिले आस्त। पृथ्वी सलिले आस्त। तर्हि आस् धातु अकर्मकः धातु। पश्यतु अग्रे। आस् धातु, सही से बैठ जाओ। आस् धातु अकर्मकः धातु। तस्य कर्ता कः? पृथ्वी। कर्त्री कः अस्ति अत्र? कर्त्री भवति अत्र पृथ्वी। तस्याः किं भवति? कर्मसंज्ञा। किं भवति? कर्मसंज्ञा नन्तावस्था भवति। तर्हि हरिः पृथ्वीं सलिले आसयत्। स्पष्टमस्ति? इदानीं ग्रन्थं पश्यामश्चेत् अत्र बहवः विषयाः सन्ति। अत्र शब्दकर्मकविषयेपि अन्यान्य विषयाः केचन तत्र उदाहृताः सन्ति, परं कालान्तरे भवन्तः ज्ञास्यन्ति अत्र। तर्हि शत्रु एकवारं कारिकाम् उच्चारयतु। स्पष्टमस्ति? क्वापि सन्देहः अस्ति किं? नास्ति। अत्र अस्मिन्नेव कालः गतः। अन्यन्तवस्थायां कपि प्रत्यय गृहीतवान् वा किञ्चित् प्रत्यय निश्चितो भवति। यथा शत्रवः स्वर्गं गतवान्, अस्य ण्यन्तवस्थायां शत्रून् स्वर्गम् अगमयत्। एष वाक्य सम्यक् अस्ति? पुनः हिंदी भाषा। बोलो। अन्यंत अवस्था में कोई पर्टिकुलर प्रत्यय लेना है या फिर कोई भी प्रत्यय चलेगा? तब तो प्रत्यय को भी अगर निंत में करेगी तो उसका बिल्कुल चलेगा। इदं तो साक्षात् किमस्ति? अगमत् इत्युच्यते चेत् तस्य लङ्लकारः मया उच्यते। गतवान् वदतु, चिन्ता नास्ति। अन्यन्तावस्था भवेत् तावदेव। स्पष्टमस्ति महोदय? अन्तिम अकर्मक धातौ आस् धातु अस्ति। अस् धातु अस्ति। आस् धातु अस्ति। तत् स तु धातु तु अकर्मकः। तर्हि अत्र सलिलम् अत्र कर्म अस्ति। न सलिलं नास्ति, सलिले अस्ति। सलिलं सलिले सलि सप्तमी अस्ति। सप्तम्यन्तं रूपमस्ति सलिले। अच्छा भवान् अस्तु अस्तु, सलिले इति सप्तम्यन्तं रूपमस्ति। अन्यः कश्चन प्रश्नः? स्वार्थिक णिचः उदाहरण स्वार्थिक णिच भक्षयति इति कृत्वा दत्तमस्ति। माता बटुना अन्नं भक्षयति इति कृत्वा एवं तत्र आगतमस्ति। अनन्तरं वक्ष्यामः। पठतु, चिन्ता नास्ति। नावगम्यते चेत् पृच्छतु। भक्षरहिंसार्थस्य न इति वचनं तत्र उपात्तमस्ति। यथा भक्षयति अत्रैव भक्षरहिंसार्थस्य न इति उच्यते चेत्, यथा बलिवर्धः शस्यं भक्षयति। बलिवर्धः शस्यं भक्षयति। बलिवर्धः जानन्ति? बैल्। बलिवर्धः शस्यं भक्षयति। तो भक्षयति यद्यपि अत्र स्वार्थिकाणिच अस्ति, ण्यन्तावस्था वक्तुं शक्यते, तथापि अत्र स्वार्थिकाणिच अस्ति भक्षयति इत्यत्र। यतोहि अयं धातुः चुरादिगणस्य अस्ति, अतः भक्षयति इत्यपि किमुच्यते? अन्यन्तावस्था एव उच्यते। अन्यः तं प्रेरयति इति बलिवर्धं शस्यं भक्षयति। रूपे भेदः नास्ति, तथापि द्विवारं णिच तत्र उत्पद्यते। एवं तत्र रूपे कश्चन विलक्षणता न भवति। स्पष्टम्? और कुछ है क्या? अस्य कर्मणि कथं प्रयोगः भवति श्वः द्रक्ष्यामः।
हलो ध्वनिः श्रूयते? इदानीम् अस्माभिः बहु सम्यक्तया लाभः प्राप्तः व्याकरणविषये। तत्र अस्माभिः एकं विशिष्टं सूत्रं पठितं, कर्मसंज्ञाविधायकम् एतत् सूत्रं वर्तते। तत्र एकः प्रश्नः वर्तते, तस्य कः उत्तरं वक्तुं शक्नोति इति अहं पश्यामि। तत्र प्रश्नः कः अस्ति चेत् पञ्चप्रकारकाः धातवः सन्ति, येषां अण्यन्तप्रयोगे यः कर्ता अस्ति सः ण्यन्तप्रयोगे कर्मसंज्ञकः भवति इति प्रतिपादितं तस्मिन् सूत्रे। ते पञ्चप्रकारकाः धातवः के सन्ति इति वक्तव्यं। सामान्यतया सरलः एव प्रश्नः इदानीं प्रायस्तु सर्वैः वक्तव्यमेव इदं। कक्षायाः केन्द्रबिन्दुः एव तदेव। गत्यर्थक बुद्ध्यर्थक शनैः गत्यर्थक गत्यर्थकः बुद्ध्यर्थकः शब्दकर्मकः आकर्मकः प्रत्यवसानार्थकः। सम्यक् प्रतिपादितम्। इदानीं यत् कोऽपि प्रश्नः भवतां वर्तते तदानीं प्रष्टव्यं। वस्तुतः केवलम् अत्र यत्किमपि अस्माभिः श्रूयते तत्सर्वम् अस्माभिः ग्रहणीयं वर्तते इति कृत्वा आनन्दतया कक्षा प्राप्तव्या वर्तते। इदानीं कालः अस्ति अस्माकं कृते बहु अल्पः न्यूनः एव कालः वर्तते, तर्हि शीघ्रतया गत्वा अत्र आगच्छन्तु। दुग्धादीनां कृते समयः अधुना इदानीं कल्पितः। 9 वादने कक्षा भविष्यति भवताम्।